दर्शनम् देवदेवस्य दर्शनम् पापनाशनम् दर्शनं स्वर्गसोपानम् दर्शनम्, दर्शनम् मोक्षसाधनम् दर्शनेन जिनेन्द्राणाम् साधूनां वन्दनेन च न चिरम् तिष्ठति पापम् छिद्रहस्ते यथोदकम् वीतराग मुखम् दृष्ट्वा पद्मराग समप्रवम् नेकजन्म कृतं पापं। दर्शनेन विनश्यति दर्शनं जिन सूर्यस्य संसारध्वान्तनाशनम् बोधनं चित्तपद्मस्य समस्तार्थ दर्शनं जिन चन्द्रस्य सद्धर्मामृतवर्षणम् जन्मदाह वर्धनं सुखवारिदे दितत्त्वप्रतिदर्शकाय सम्यक्त्वमुख्याश्च गुणाश्रयाय प्रशान्तरूपाय दिगम्बराय देवादिदेवाय नमोजिनाय चिदानन्तेकरूपाय जिनाय परमात्मने परमात्मप्रकाशाय नित्यम् शुद्धात्मने नमः अनन्तानन्त संसारा सन्तति छेदकारणम्